विना व्यं कटेशम् ननाथो न नाथ सदा वयं कटेशम् स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं व्यङ्कटेश प्रयच्छ प्रयच्छ ஸ்ரீமதே ராமானுஜாய நமக சுப்பிரபாத்தம் துயில் எழுப்புதல் ராமானுஜமுனி கைங்கரிய சபா திருமுற்றத்து அடியார்குழாங்களுக்கு சபா சார்பாக அநேக தெரிவித்துக் கொள்கிறோம் ஸ்ரீ பட்டர் அருளிசெய்தீத பாவனஸ்வச்சதோயா प्रवहति मणिमुक्ता नाम कापि स्रवन्ती परमपथविभूतिं भावयन्ती कोष्ठी पुलकयति मुतं नः पूरनलपम्य रम्या श्री अन्ननरुलिय श्रीयतिराजमङ्गलम् श्रीशैलपूर्णकृपया श्रीरामायणमर्ततः பக்தியாயேன தஸ்மை தஸ்மைதிராஜாய மங்களம் திருமலை நம்பியின் கருணையாலே அவரிடமிருந்து பக்தியுடன் ஸ்ரீராமாயணப் பொருளை உபதேசம் பெற்ற யதிராஜருக்கு மங்களம் விளைக ஸ்ரீமதே ராமானுஜாய நமக ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம் ेवम्भूतमत्कैङ्कर्यप्राप्त्युपायतया अवक्लिप्तसमस्तवस्तुविहीनोऽपि अनन्ततद्विरोधि पापाक्रान्तोऽपि अनन्तमदपचारयुक्तोऽपि अनन्तमदीयापचारयुक्तोऽपि अनन्तसह्यापचारयुक्तोऽपि एतत् कार्यकारणभूतानादिविपरीताहङ्कारविमूढात्मस्वभावोऽपि एतदुभयकार्यकारणभूतानादिविपरीतवासना सम्बद्धोऽपि एतदनुगुणप्रकृतिविशेषसम्बद्धोऽपि एतन्मूलाध्यात्मिकाधिभौतिकाधिदैविक सुख दुःख तथेतु तदितरोपेक्षणीय विषयानुभव ज्ञान सङ्कोचरूपमच्चरणा रविन्दयुगणैकान्तिक परभक्ति परज्ञान परमभक्ति विघ्नप्रतिहतोऽपि येन केनापि प्रकारेण द्वयवत्तात्वम् केवलम् मदीययैव दयया निःशेष विनष्ट सहेतुक मच्चरणा रविन्दयुगलैकान्ति काच्यन्तिक का, परभक्ति परज्ञान परमभक्ति विघ्नः मत्प्रसादलब्ध मच्चरणा मत रविन्दयुगणैकात्यन्तिक का, परभक्ति परज्ञान परमभक्तिः मत्प्रसादादेव साक्षात्कृत यथावस्थित मत्स्वरूप गुणविभूतिलीलोपकरणविस्तारः अपरोक्ष सिद्धमन्येयं यतः मद्दास्यैक स्वभावात्मस्वरूपः मदेकानुभवः मद्दास्यैक प्रियः परिपूर्णानवरत नित्य विशदतमानन्य प्रयोजनानवधिकातिशय प्रिय मदनुभवस्थु जनितानवधिकातिशय प्रीतिकारिता शेषावस्थोचिता शेष नित्य किङ्करो भूतिकाधिदैविक दुःखविघ्नगन्धरहितस्त्वम् द्वयमर्थानुसन्धानेन सह सदैवम् वक्ता यावच्छरीरपातम् अत्रैव श्रीरङ्गे सुखमास्वा श्रीमते रामानुजाय नमः श्रीगोविन्दोविन्दगोविन्दः अस्य महापुरुषस्य श्रीविष्णोराज्ञया महा श्री प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वत मन्वन्तरे तमे कलियुगे प्रथमे बाते जम्बूद्वीबे भारतवर्षे वरदघण्टे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्धमाने व्यवहारिहे षष्ट्याः संवत्सराणाम् मध्ये त्रोतिनाम संवत्सरे दक्षिणायने शुक्लपक्षे वर्षऋतौ कन्यामासे पौर्णमावास्यायाम् अस्याम् शुभदिथौ भौमवासर युक्तायाम् सदभिषनक्षत्र युक्तायाम् श्रीविष्णुयोग श्रीविष्णुकरणशुभयोग शुभकरणुण विशेषेण विशिष्टायाम् अस्याम् शुभदिथौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपम् अद्य करिष्ये ஸ்ரீமதே ராமானுஜாய நமக ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம்